भारतीयैकतासाधकं संस्कृतं भारतीयत्वसम्पादकं संस्कृतं ज्ञानपुञ्जप्रभादर्शकं संस्कृतं सर्वदानन्दसन्दोहदं संस्कृतम् सर्वमस्तिष्कसंस्कारकं संस्कृतं सर्ववाणीपरिष्कारकं संस्कृतं सत्पथप्रेरणादायकं संस्कृतं सद्गुणग्रामसन्धायकं संस्कृतम् विश्वबन्धुत्वविस्तारकं संस्कृतं सर्वभूतैकताकारकं संस्कृतं सर्वतः शान्तिसंस्थापकं संस्कृतं पञ्चशीलप्रतिष्ठापकं संस्कृतम् त्यागसन्तोषसेवाव्रतं संस्कृतं विश्वकल्याणनिष्ठायुतं संस्कृतं ज्ञानविज्ञानसम्मेलनं संस्कृतं भुक्तिमुक्तिद्वयोद्वेलनं संस्कृतम् धर्मकामार्थमोक्षप्रदं संस्कृतं ऐहिकामुष्मिकोत्कर्षदं संस्कृतं कर्मदं ज्ञानदं भक्तिदं संस्कृतं सत्यनिष्ठं शिवं सुन्दरं संस्कृतम् शब्दलालित्यलीलावनं संस्कृतं चारुमाधुर्यधारागृहं संस्कृतं विश्वचेतश्चमत्कारकं संस्कृतं पूर्वजानां यशस्मारकं संस्कृतं पूर्वजानां यशस्मारकं संस्कृतं पूर्वजानां यशस्मारकं संस्कृतम्